यशुचिः प्रयतो भूत्वा जुहुजादाज्यमन्वहम् श्रियः पञ्चदशर्चञ्च श्रीकामः सततं जपेतु आनन्दः कर्दमश्चैव चिक्लीत इति विश्रुताः ऋषयस्तेऽत्रयः पुत्राः स्वयं श्रीदेवदेवता पद्मानने पद्मवूरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदाजि च गोदाजि धनदाजि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तिष्वाजा विगोरधं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः इन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेजसोमं पिब सोमं पिबत वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न च मात्सर्जन्न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषोजिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व व्यासा पद्मासनस्था विपुलकटितटी पद्मपुत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रियैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीन्दां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ अष्टाचक्र ॐ अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य यामुखे तजामासगुं सृजामसि ॐ वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन यदास्ते कर्पूरानन्ददिव्यमङ्गलनीराजनं सन्दर्शयामि नीराजनानन्तरं पुष्पार्घ्यं समर्पयामि रक्षान् धारयामि नमस्करोमि ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः परुषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्ति वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं सुतरसितरसे नमः अग्नेः त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पूश्च पृथ्वी बहुलान उर्वे भवातोकायतनया यशंयोः विश्वानि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितादिपर्षि अग्ने त्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं भवेम परमात्सधस्तात्
सनः परुषदति दुर्गानि विश्वाक्षामद्देवो अतिदुरित स्वाञ्जाग्ने अस्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयिजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवी लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ जातवेदसे सुनवाम सनः परुषदति दुर्गानि विश्वानावेव सिन्धुन् त्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं नमः अग्ने त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा ओश्च पृथ्वी बहुलान उर्वी भवातोकायतनया योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादिरिदातिपर्षि मनसा कृणानोऽस्माकं बोध्यविदा तनूनां पृतनाजितगो सहमानमुग्रमग्निगो हुवेम परमात्सधस्तात् सनः परुषदति दुर्गानि विश्वाक्षामद्देव अतिदुरितात्यग्निः प्रत्नोषिकमीड्यो अध्वरेषु सनाच्यहोतानव्यश्चसत्सि स्वाञ्जाग्ने तनुवं पिप्रजस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयिजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोकैहमादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् आवाहित देवता सहित वाराही देवतायै नमः पुष्पाञ्जलिं समर्पयामि प्रदक्षिण नमस्कारं समर्पयामि यानि कानि च पापानि जन्मान्तरकृतानि च प्रदक्षिण पदे पदे पामोहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वरी रक्ष रक्ष जगदीश्वरी आत्मप्रदक्षिण नमस्कारान् समर्पयामि यस्य स्मृत्या च नामोक्च तपः पूजा क्रियादिषु न्यूनं संपूर्णतां याति सज्जो वन्दे तमच्युतं नमस्कारं చేసుకొని చెప్పండి మంత్రహీనం క్రియాహీనం భక్తిహీనం మహేశ్వరి యత్పూజితం మయా దేవి పరిపూర్ణం तदस्तु ते अनेन मया कृतेन एकादश दिन वाराही दीक्षा पूजनेन भगवती सर्वात्मिका वाराही सुप्रीणातु वाराही देवतार्पणमस्तु स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलं आयुष्यं तेजः आरोग्यं देहि मे हव्यवाहन श्रियं देहि मे हव्यवाहन ओं नम इति ओम शतंजीव शरदो वर्धमान इत्यपि निगमो भवति शतं वर्धयन्ति शतमेनमेव शतात्मानं भवति अनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः शतंजीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति शतं दीर्घमायुर्मर्दये वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति ऐश्वर्यं भवति शतमिति शतं दीर्घमायुः शतंजीव शरदो वर्धमान इत्यपि निगमो भवति शतमिति दीर्घमायुर्मर्दयेन वर्धयन्ति मेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति
दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति मनोरथाः परिपूर्णा भवन्तु यजमानस्य सङ्कल्पितसिद्धिरस्तु यजमानस्य एकादश दिनवाराही देवता दीक्षा संपूर्णता सिद्धिरस्तु वाराही देवता प्रसादेन यजमानस्य संकल्पित समस्त कार्याणि राजद्वारे राजमुखे सर्वदा दिग्विजय सिद्धिरस्तु यजमानस्य संकल्पित समस्त कार्येषु अंतःशत्रु बहिःशत्रु निवृत्ति द्वारा मानसिक शारीरिक आरोग्य सिद्धिरस्तुति भवन्तः श्रीमन्तः महान्तो अनुगृह्णन्तु वाराही देवता प्रसादेन यजमानस्य जन्मराशिवशातु जन्मांशवशातु नामराशिवशातु नामांशवशातु ये ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेषां ग्रहाणाम् अत्यन्त आनुकूल्य शुभफलावाप्तिरस्तु वाराही देवता प्रसादेन अष्टलक्ष्मी देवता स्थिरनिवास सिद्धिरस्तु अखंड ऐश्वर्याभिवृद्धिरस्तु वंशाभिवृद्धिरस्तु चिंतित मनोरथ सिद्धिरस्तु धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावनास्तु विश्वस्य कल्याणमस्तु गवां संरक्षणमस्तु लोकाः समस्ताः सुखिनो भवन्तु हर नमः पार्वती पतये हर हर महादेव हर।